दिव्यापराधक्षमापन्नस्तोत्रं न मन्त्रं नो यन्त्रं तदपि च न जाने अस्तुतिमभो न ध्यानं तदपि च न जाने स्तुतिकथा न जाने मुद्रास्ते तदपि च न जाने विलपनं परं जाने मातस्त्ववदनुशरणं क्लेशहरणं विधेराज्ञानेना द्रविनविरहेणा लसतया विधेयासा त्वा चरणयोर्यं च्युतिर्भूत तते तत्क्षन्तव्यं जननि सकलो ध्वरिणि शिवे कुपुत्रो जायेत क्वचिदपि पुमाता न भवति पृथिव्यां पुत्रास्ते जननि बहवशन्ति सरला परं तेषां मध्ये विरलतरलोऽहं तव श्रुतः मदीयोऽयं त्यागः समुचितमिदं नो तव शिवे कुपुत्रो जायेत क्वचिदपि न भवति जगन्मातर्मातस्त्व चरणसेवा न रचिता न वा दत्तं देवी दर्विणमपि भोस्तव मया तथापि तं स्नेहं मयि निरुपं यत प्रकुरुषे कुपुत्रो जायेत क्वचिदपि माता न भवति परितक्त्या देवा विविधविधिसेवा कुलतया मया पञ्चाशीते रधिकपमनि तु वयसि इदानीं मातस्त्व अधिकृपाना विभविता निरालम्बो लम्बो दरजननिकङ्गामि शरणं स्वपाको जलपाको भवति मधुपाकोपमगिरा निरातङ्कोरङ्को विहरति परणे करने विशति मनुवरणे फलमिदं न या को जानी जननि जपनीयं जपविधो चिताभस्मालेपो गरलमशनङ्कपटधरु जटाधारी कण्ठे भुजगपतिहारी पशुपति कपालीभूते भूतेसो भजति जगदीशामीं भवानी त्वत्पानी ग्रहणपरिपाटीफलमिदं नमो च श्याकाङ्क्षा भवविभववाञ्छापि च न मे न विज्ञानापेक्षा शशी मुखी सुखे छापी न पुनः अत स्व सन्यासे जननी जनन आतुमम वै मृा रोद्रणी शिव शिव भाननीति जपता नाराधिता से विधि विविधोपचार चिंतन पर्णेर्लकीर्तं वचोभिः श्यामे तमे किञ्चनं मध्य धत्से कृपामुचितं परमं तवैव आपसुमगनं स्मरणं त्वदीयं करोमि दुर्गे करुणान्वेशि नेतच्छठ त्वं मम भाववेथ क्षुधा तृषार्ता जननि अस्मरन्ति जगदम्मविचित्र किं परिपूर्णा करुणास्ति चेन्मयि अपराधं परमपराधं परं न हि माता सम्पुच्छति सुतं मतशमपातकी नास्ति पापाग्नित्वत्समानैः एवं ज्ञातवा महादेवी यथा योग्यं तथा कुरु होली दुर्गा माता की जय